श्री राम जय जय राम, श्री राम जय जय राम। नारायण समारंभां शंकराचार्य मध्यमां ईश्वराचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्री गुरुचरण सरोज रज निज मन मुकुर सुधार, वर्णो रघुबर विमल जसु जो दायक फल चार। ओम श्री सीताराम नमो महेश्वराभ्यां नमो सेकादशमी दक्षिणेश्वरधामकाशीनते नमः। ओम नमो ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता ओम अथ श्री भगवानुवाच मय्यासक्तमनाः पार्थो योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः यज्ज्ञात्वा नेह भूयो अन्यज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यदति सिद्धये यत्तामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो अनलो वायुः खं मनो बुद्धिरेव च अहंकारम् इतीयं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्तस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो यदेदं धार्यते जगत्। एतद्योनीति भूतानि सर्वाणीत्युपधारये अहं कृष्णस्य जगतः प्रभुः प्रलयस्तथा। मत्तः परतरं नान्यत् किंचिदस्ति धनंजय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसो अहमप्सु कंते प्रभास्मि सत्सूर्योः प्रणवः सर्ववेदेषु शब्दाखे पौरुषं नुषु। पुण्यो गन्धा पृथिव्यां च तेजस्यास्मि विधावसो जीवनं सर्वभूतेषु तपस्यास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं। बलं बलवतां चाहं कामरागे विवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभो। यचैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैर्देभिः सर्वमिदं जगत् मोहितं नाभिजानन्ति मामेभ्यः परमव्ययम्। दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढ़ा प्रपद्यन्ते नराधमाः मायया परिहृतज्ञान आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिजो अर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नियुक्तो एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनो अत्यर्थमहं स च मम प्रियः। उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा दुर्लभः। कामैस्तैर्हृता ज्ञाना प्रपद्यन्ते अन्यदेवताः तं नियममास्थाय प्रकृत्या निहिताः स्वया। यो यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्याचलं श्रद्धां तामेव विदधाम्यहम्। स तथा श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान्। अन्तवन्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मां बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाशः सर्वस्य योगमाया समावितः मूढ़ो अयं नाभिजानाति लोको मामजमव्ययम्।
वेदाहं समतीतानि वर्तमानानि चार्जुनो भविष्याणि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसमुत्थेने द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहविनिर्मुक्ता भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रित्य यतन्ति ते ब्रह्म तद्विदुः कृष्णमध्यात्मं कर्म चाखिलं। साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तो चेतसः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान विज्ञान योगो नाम 7वां अध्यायः। श्रीराम जय राम।